ॐ श्रीमहागणाधिपतै नमः उदञ्चि काञ्चीनगरनिलये त्वत्करुणया संवृद्धा वाग्धाटी कवयता। उपादत्ते मारप्

श्रियं विद्यां दध्याजननि न मातां कीर्तिममितां सुपुत्रान् प्राधत्ते तव चटिति कामाक्षि करुणा त्रिलोक्या आधिक्यं प्रणयिनी प्रणामस्व पाते समितदुरिते किं कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सधालोकं नीलं चिकुरचितलो रोलम्ब निकरम् गिरां दूरं स्मेरं द्रुतशिशिकिसोरं पशुपते दृशां भोग्यं योग्यं तु हि न गिरिभाग्यं विजयते घनस्यामान् कामा तकमहिषि कामाक्षि मधुरा दृशां पातानीता नीता अमृतजलसीतान् भवोत्पाते भीते महि वितिरनाधे भी दृढभवः मनस्सोके मूके हिमगिरिपताके करुणया न्यतानामन्धानां भवनगळभन्दा कुलधियां स धान्ध्यं बृन्धाना अभिलषितसन्तानलतिकां चरन्तीं कम्पायास्तटभुवि सवित्रीं त्रिजगतां। स्मरामस्तां नित्यं स्मरमथनजीवा तु कलिकां परा विद्याहृत्या श्रितमदनविद्या मरकतः प्रभानीलालीला लीला परमसितसुलायुधमनाः तमःपूरं दूरं पौरं दर पुरीः मृगाक्षी कामाक्षी कमलतरलाक्षि नयतु मे अहन्त आहंत, अहंता क्यामत्कं कबलयति आयन्त हरिणी हठात् संविद्रूपं हरमहिषि सस्यां कटाक्षव्याक्षे कटाक्षव्याक्षी पप्रकटहरि पाषाण्पटलैः इमामुच्चैरुच्चाटय झटति कामाक्षि कृपया बुध बुदेवामुके वा तव पतति अस्मिन् क्षणमशो कटाक्षकामाक्षी प्रकटजडिमक्षोदपटिमा कथङ्कारं नास्मयि करमुकुलचूडालमुकुटा नमो वाकं ब्रूयर्नमुचि परिपण्डिप्रभृतयः प्रतीचिं पश्यामः प्रकटरुचिनि वारकणिकाः प्रभासद्रीचिनां प्रदलितषडादारकमला चरन्तीं सुषुम्ने पदि परपदेन्दु प्रविकलः सुधार्द्रां कामाक्षी परिणतपरञ्ज्योति हृदयां जम्फराति प्रभृतिमुकुटि पादयो पीठयन्ति गुम्फान् वाचां कविजनकृतान् स्वेर आरामयन्ति सिम्बालक्ष्मी मणिगणरुचां पाटलै प्रापयन्ति कम्पतीरे कविपरिषदां जृम्बिते भाग्यसीमा चन्द्रासि चन्द्रापीडां चतुरवदनां चञ्चलापाङ्गलीलां कुन्तस्मेरां कुचभरनतां कुन्तलोद्धूतभृङ्गाम् तेर्मदनसिखिनं मां सलं दीपयन्तीं कामाक्षी तां कविकुलगिरां कालाम् कालाम्बोधप्रकरनुशमा कान्ति तज्जयन्ती कल्याणानामुदयसरणिः कल्पवल्ली कवीनां कन्दर्स्पारेः प्रियसहचरी कल्मषाणां निहन्त्री काञ्चीदेशम् तिलकयति सा कापि कारुण्यसीमा वो रीकुर्वन्नरसिजतटे चातुरीं भा नयनयुगले पारिपन्ध्यं वितन्वन् रेविहरति रुचा मोघयन् मेघशैली कोकद्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः काञ्चीलीला परिचयवती कापि लक्ष्मीः झाढारण्ये हुतव जन्मभूमि कृपाया आन आकन्दश्री चातुरी कोकिलानाम् मार्धे भूयान् मम नयनयोर्मान्मधि कापि विद्या सेतुर्मातर्मकरकतमयो भक्तिभाजां भवाब्दो लीलालोला कुवलयमया आन्मथी वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि कालञ्चनाली मत्कं धुक्कं शिथिलयतु ते मञ्जुला पाङ्गमाला व्यावृण्वाणाः कुवलयदुलप्रक्रिया वैरमुद्रा व्याकुर्वाणा मनसि च महाराज साम्राज्यलक्ष्मी काञ्चीलीला विकृति रसिके काङ्क्षितं न क्रियासुः बन्धच्चेदे तव नियमिनां पद्धदीक्षा कटाक्षा कालाम्बोधे ससिरुचिदलं कैतकं दर्शयन्ति मध्ये सौदामनि मधुलिहां मालिकां राजयन्ति हंसारावं विकचकमले मञ्जुमुल्लासयन्ति कम्पातीरे विलसति न वा कापि कारुण्यलक्ष्मी चित्रं चित्रं निज मृदतया भर्त्सयन् पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजातश्चैलान्नतजलनिदेहे ैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मे ताम्राभोजं जलधनिकटे तत्र बन्धूकपुष्पम् तस्मिन् मल्ली कुसुमसुषमां तत् त्रवीणानि नादं व्यावृण्मानाः सुकृतलहरी कापि काञ्चीन गर्याः मैशानी सा कलयति तरा महीन्द्रजालं विलासम् आहारांशम् त्रिदशसदशामाश्रये चातकाना आकाशोपर्यपि च कलयन्नालयं तुङ्गमेषां कम्पातीरे विहरति तीरां कामदेनु कवीनाम् मन्दस्मेरो मदननिगमप्रक्रिया सम्पधाय अर्ध्रीभूतैरविरलकृपैरातलीलाविलासैः स्तापूर्णैरधिकचपलै रञ्चितामोजशिल्पै कान्तेर्लक्ष्मी ललितभुवनैः कान्तिकैवल्यसारैः कास्मल्यं न कबलयतु सा कामकोटिकटाक्षैः यनै आन्हरीम् आधुन्वत्यै तरलनयनै राङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषा मातः काञ्चीपुरायै अस्माकीनं हृदयमखिलै रागमानां प्रपञ्चौ राराध्यायै स्पृहयति तरामादिमायै जनन्यै दूरं वाचां सदसां दुःखसिन्दोस्तरित्रम् मोहक्ष्वीलक्षितरुघवनि तीक्ष्णधारं कुठारं कम्पातीरे प्रणयकविभिर्वण्णितौजरित्रं स्यान्त्यै नेवि सकलविपदां शाङ्करं तत्कलत्रं। कण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातभस्त्रीः सुण्डीरत्वं निजपदजुषां शून्यतन्त्रं दिसन्ति तुण्डीराख्ये महति विषमे स्वर्णवृष्टिप्रदात्री चिंदी देवी कलयती रिचंद्रचूालचूली भवति सग्रूहि पूुषो मेरुन्वा युकोणे मदन निगम प्राभवीती यत्प्रीत्यैवत्रिजगदीपो जृम्पते किं पचानः कं पातिरे जयति महान् कश्चिदोजो विशेषः धन्या धन्या गतिरिह गिरां देवि कामाक्षी कामे निञ्जाम्भिञ्जात्स पति चडतां कल्मषादुन्मिषन्ति साद्वीमाद्वीरसमधुरता भुञ्जनी मञ्जुरीतिः वाणी वेणी झटिति सृ वृणतात् स्वर्धुनि स्पर्धिनी माम् यस्या वापी हृदयकमलं कौसुमी योगभाजा यस्या यस्यापेति श्रुतिपरिचलन्मोणि रत्नस्य काञ्ची सा ने सोमाभरणमहिषी साधयेत्काङ्क्षितानि ये का माता सकलजगता मेयुषि ध्यानमुद्रा एकाम्राद्धीश्वरचरणयोरेकातना समन्धी ताटङ्कोज्झन्मिनि गणरु चा ताम्रकण्डप्रदेश प्रदेशा स्तभितरु च तापसि कापि बाला दन्ता प्रकटनकरी दन्तिभिर्मन्दयानै मन्धाराणां मदपरिणति मद्धति मन्दहासे अङ्कुराभ्यां मनसि च तरोरङ्किर्तोराकुचाभ्याः मन्दः काञ्ची जगतामाधिमा जगता माधिमा कापि माता प्रियं भककुटुम्बिनी त्रिपुरसुन्दरिमिन्दिरा पुलिन्दपतिसुन्दरी त्रिपुरभैरवी भारती मतङ्गकुलनायिका महिषमर्धिनीं मातृका भणन्ति विबुधोत्तमादिकृतिमेव कामाक्षिते महितरम्य महितरम्यकम्पातटी कुटीर कवि हारिणी कुटिल भोद संहारिणी सदा भवतु कामिनी सकल देहिना स्वामिनी कृपाति सय किंकरी मम विभूतये शांकरी जड़ा जडाः प्रकृतिनिर्धन जनविलोचना रन्तुधा नराजननि वीक्षणां क्षणमवाप्य कामाक्षिति वचस्सु मधुमाधुरिं प्रकटयन्ति पौरन्दरी विभूतिषु विडम्बना

कृतत्रिपुरशासनसृजनशीलितोपासना दृशोऽसरणिवस्नुते मम कदानुकांक्षीपुरे परापरमयो हि नां मनसि कला पुष्क परमयोगिना मनसी चिक्कला पुष्क कवीन्द्रकृधरी पीगृहितंची पुरी करुणा झरी रक्षा करी मन पददवीयसि मदनशासनप्रेयसि महागुणगरीयसी मम दृशोऽस्तु नेदीयसि धनेन नरमामहे कलचनान्न सेवामहे न चापलय मामहे भवभयान्न धूयामह स्थिरानुमहेतरां मनसि किञ्च काञ्चि रतः स्मरान्तकुटुम्भिनि चरणपल्लवोपासना सुराः परिजनाव कुर्मन् सिजाय वैरायते त्रिविष्टपनितं निचतटी च केळीगिरिः गिरः सुरभयो वयं तरुणिमा दरिद्रस्य च कटाक्षसरणोक्षणं निपतितस्य कामाक्षिते पवित्रयजगत्रयी विबुधबोद्ध जीवातुभिः पुरत्रयविमर्तिनः पुलककञ्चुली धायिभिः भगक्षय विचक्षणैव्य स न मोक्षणैर्वीक्षणै निरक्षरशिरोमणि करुणयैव कामाक्षिप्मा कदाकलितकेलनाः करुणयैव काञ्चीपुरे कलायमुकुलिशः शुभकदम्बपूर्वाम् कुराह पयोधर भरालसा कवि जनेशु ते बंदुरा पले पचेली मकृसार सा पचेली मकृपार सा परिपतंती मागे दृसो अशोध्यमचलोद्भवं हृदयनन्दनं देहिना मनर्घमधि काञ्चित् किमपि रत्नमुद्योतते अनेन समलङ्कृता जयति शङ्कराङ्कुस्तली कथास्य मम मानसम प्रजति पेटी का विब्रमम तर्यामृत रसप्लुता जगति नित्यमंतस्यरी भूनामपि बहिश्चरी परमसंविधिं कांतिकानां महद्भीर परोक्षिता सततमेव काक्षी पुरे महान्वहमहं मतिर्मनसि भातु माहेश्वरी तमोविपिनधाविनं सततमेव पूरेहि विहार विहाररसिकापरा परमसंविधुर्वेरुहे तटाक्षनिकलैर्दृढं हृदयतुष्टतं चिरं नयतु मामकं त्रिपुरवैरसीमन्ति त्वमेव सति चण्डिका त्वमिह देवी चामुण्डिका त्वमेव परमातृका त्वमसि योगिनि रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटि जयाः त्वमेव विजया त्वयि त्रिजगदम्बकिं भ्रूमही परे जननी पार्वती प्रणतपालिनि प्रातिभः प्रधात्रि परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनि त्रिपदसङ्गिनि त्रिक्षणि त्रिशै मयि वीक्षणं मयि निदेहि कामाक्षिते मनो मधुकरोत्सवं निदधति मनीषाजुषां स्वयं ब्रभव वैकिरि विपिनवेदिकालाम्बिनी सदासिरता कृपा मधुरसेन कम्पातटे चराचरविरायि चरति कापि चिन्मन् चरि कलावती कलापृतो मुकुटसेम्नि लीलावती स्पृहावती महेश्वरे भुवनमोहने भास्वती प्रभावति रमे सदा महितरूपशोभावती त्वरावति परे सतां गुरुकृपाम्बुधारावती try